ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एवं वर्तन्ते। पूर्वं धातुः उपसर्गेण युज्यते इति मतप्रदर्शनम्। पूर्वं धातुः साधनेन युज्यते इति मतान्तरप्रदर्शनम्। कीदृशम् उपसर्गकार्यम् अन्तरङ्गं भवति इति निरूपणम्। विशेषापेक्षं बहिरङ्गम् इति मतनिरूपणम्। मतुप्सूत्र भाष्यविचारः इत्येवमाद्याः विचाराः अद्य अत्र प्रस्तूयन्ते। गतपाठेषु असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा यथोद्देशपक्षे कार्यकालपक्षे पक्षद्वयेपि त्रिपाद्यां प्रवर्तते इति निरूपितम्। तत्र एवमेव समकालप्राप्त बहिरङ्गासिद्धत्वस्य ज्ञापकम् ओमाङ्गोश्च इति सूत्रस्थम् आङ्ग्रहणम् अस्ति इति सम्यक् निरूपितम्। तत्रैव खट्वोढः इत्यत्र कथञ्चित् आङ्ग्रहणस्य सार्थक्यम् अस्ति इति बहुभिः तत्र प्रदर्शितं। परं तन्न आङ्ग्रहणं व्यर्थमेव, व्यर्थीभूय समकालप्राप्तबहिरङ्गासिद्धत्वं ज्ञापयति इति ग्रन्थकारेण निरूपितं। ते च विषयाः अस्माभिः पूर्वम् अधीताः। सम्प्रति अयम् एकः मुख्यः विचारः अस्ति। पूर्वं धातुः उपसर्गेण युज्यते अथवा साधनेन युज्यते वा इति। अस्याः प्रक्रियायाः आरम्भः एवमस्ति। लोके अनुभवति, पराभवति, एवं रीत्या तत्र प्रयोगाः दृश्यन्ते। तत्र मध्ये धातुः अस्ति, पूर्वम् उपसर्गः अस्ति, तदनन्तरं साधनबोधकप्रत्ययः नाम कर्तृकर्म लकार लकाराः, कर्तृकर्मणि विहिताः लकाराः अपि तत्र सन्ति। वैयाकरणानाम् एषा जिज्ञासा। मध्ये धातुः अस्ति, तस्य पूर्वम् उपसर्गः अस्ति, अनन्तरं साधनबोधकप्रत्ययः अस्ति। मध्ये विद्यमानस्य धातोः पूर्वम् उपसर्गेण योगः भवति वा अथवा साधनबोधकप्रत्ययेन योगः भवति वा इति जिज्ञासा। तत्र केचन वदन्ति पूर्वं धातुः उपसर्गेणैव युज्यते। यद्यपि एवं क्रमः अस्ति खलु, अनुभवति, पराभवति इत्येवं रीत्या आदौ उपसर्गः दृश्यते, अनन्तरं धातुः दृश्यते, ततः परं साधनबोधकप्रत्ययः दृश्यते। अतः यथाक्रमं पूर्वं धातोः उपसर्गेण योगः भवति, ततः परमेव साधनबोधकप्रत्ययेन योगः भवति इति। अत एव अनुभूयते इत्यत्र कर्मणि लकारः भवति इति ते वदन्ति। अनुभूयते इत्यत्र धातुः अस्ति भूधातुः। भूधातोः सत्तार्थः। अयञ्च धातुः अकर्मकः अस्ति। धातवः द्विधा सन्ति, सकर्मकाः अकर्मकाः इति। तत्र अयं धातुः अकर्मकः। अकर्मकधातुभ्यः कस्मिन् अर्थे लकाराः भवन्ति इति चेत् तदानीं सूत्रमस्ति लः कर्मणि च भावे च अकर्मकेभ्यः इति। अनेन सूत्रेण सकर्मकेभ्यः कर्मणि कर्तरि लकाराः विहिताः।
अकर्मकेभ्यः भावे कर्तरिलकाराः विहिताः। एवञ्च कर्तरिलकारस्तु उभयोः भवति, सकर्मकेभ्यः अपि भवति, अकर्मकेभ्यः अपि कर्तरिलकारः भवति। अकर्मकेभ्यः भावे विशेषः, सकर्मकेभ्यः कर्मणि विशेषः। प्रकृते भूधातुः अकर्मकः इत्युक्तं खलु, अतः अकर्मकेभ्यः इदानीं विशिष्य भावे प्रत्ययः भवति। परन्तु अनुभूयते इत्यत्र तावत् कर्मणि लकारः अस्ति। कथं कर्मणि लकारः इति चेत् तत्र अनु इत्युपसर्गेण भूधातोः पूर्वं योगः भवति, अतः अनुभवः इदानीं कर्म अस्ति। अनुभवरूपकर्मणः सत्वात् अत्र अयं धातुः सकर्मकः भवति, सकर्मकत्वात् कर्मणि लकारः भवति। एतत् सर्वं कदा संगच्छते इति चेत् पूर्वं धातुः उपसर्गेण युज्यते इति कथनात् संगच्छते। अतः पूर्वं धातोः उपसर्गयोग एव भवति इति केचन वदन्ति। अन्ये एवं वदन्ति पूर्वं धातुः साधनेन युज्यते इति वदन्ति। तत्र कारणं किम् इति परिशीलयामश्चेत् अत्र धातुः अस्ति, धातोः फलव्यापार उभयार्थकत्वं वैयाकरणैः अङ्गीक्रियते। अतः तत्र व्यापारः अस्ति। व्यापारः नाम क्रिया। क्रिया अपि कीदृशी क्रिया धातुना बोध्यते इति चेत् असत्वभूतक्रिया धातुना बोध्यते इति सिद्धान्तः अस्ति। अतः असत्वभूतधातो क्रियायाः साधनाकाङ्क्षा आदौ भवति। साधनाकाङ्क्षा नाम साधनं नाम कारकं, कर्तृकर्मादि कारकाणाम् आकाङ्क्षा भवति। अतः तद् आकाङ्क्षा शान्त्यर्थम् आदौ धातोः कर्तृकर्म लकारादिना साकं योगः वक्तव्यः। तदानीं यद्यपि धातुः क्रियावाचकः भवति, परन्तु यदा साधनबोधकप्रत्ययोत्पत्तिः भवति तदनन्तरं धातुना परिनिष्ठिता क्रिया भासते। अतः इदानीम् उपसर्गयोग्यता धातोः भवति, अतः पश्चात् उपसर्गयोगः भवति इति अन्ये वदन्ति। एतेषाम् आशयः एवं निरूपितः। अत्र पूर्वं धातुः साधनेन युज्यते इत्यस्य साधनेन साधनबोधकप्रत्ययेन नाम कर्तृकर्मादि लकारेण युज्यते, सम्बध्यते। तदनन्तरं परिनिष्ठितक्रियायाः भानात् उपसर्गेण सम्बन्धः भवति इति। पूर्वं धातुः साधनेन युज्यते वा, पूर्वं धातुः उपसर्गेण युज्यते वा इति कश्चित् पूर्वं धातुः उपसर्गेण युज्यते इति कथनात् भवता इदानीं पूर्वं धातुः साधनेन युज्यते इति वदति वा, तत्र किमपि प्रमाणमस्ति वा इति चेत् प्रमाणमस्ति। अस्माकं भाष्यं सुट्कात् पूर्वः इति सूत्रस्थं भाष्यम् अत्र प्रमाणमस्ति। तत्र एवमस्ति, पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्युक्त्वा नैतत्सारं पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति सिद्धान्तितम्। सिद्धान्तितम् इति पदं तत्र नास्ति। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति पूर्वमुक्त्वा तदनन्तरं तथा न, पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण, अतः अयमेव सिद्धान्तः इति ग्रन्थकर्तुः आशयः। अतः पूर्वं धातुः साधनेनैव सम्बध्यते न तु उपसर्गेण इति। तर्हि अनुभूयते इत्यत्र इदानीं कर्मणि लकारः कथं भवति? यतोहि तत्र अनुभवरूप कर्म अस्ति चेत् तदानीं भूधातुः सकर्मकः भवति। सकर्मकत्वात् अनुभूयते इत्यत्र कर्मणि लकारः भवति। इदानीं पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति यः सिद्धान्तः इति भवता उच्यते, तर्हि अत्र इदानीं
अनु इत्युपसर्गयोगः पूर्वं नास्ति। तथा चेत् इदानीम् अत्र कर्मणः अभावात् कर्मणि लकारः न भवति खलु इति चेत् तत्र एवमुच्यते वस्तुतः धातुरेव विशिष्टार्थबोधकः भवति। इदानीं भूधातोरेव सत्ता इत्येव अर्थो न, अनुभवरूपः अर्थः भूधातोरेव। अतः इदानीम् अनुभवरूपार्थबोधकत्वात् अयं धातुः सकर्मक एव भवति, सकर्मकत्वात् कर्मणि लकारः भवति इति। तर्हि यदि भूधातुनैव अनुभवरूपार्थः बोध्यते चेत् तर्हि उपसर्गस्य अवसर एव नास्ति खलु। तर्हि इदानीं भूयते इति अनुभूयते इत्यर्थे प्रयोक्तुं शक्यते वा इति चेत् तथा न। शब्दप्रयोगः कुतः क्रियते? श्रोतुः बोधो भवतु इत्याशयेन क्रियते। अतः श्रोतुः भवतः एतादृशं चिन्तनम् अस्ति चेदपि श्रोत्रा तद् ज्ञातव्यं खलु। कदा सः ज्ञास्यति इति चेत् उपसर्गयोगे सत्येव ज्ञास्यति। अतः द्योतक उपसर्गयोगः अनन्तरं भवति। अतः कर्मणि लकारः पूर्वं धातुः साधनेन युज्यते इति पक्षेपि सङ्गच्छत एव इति। अत्र सुट्कात् पूर्वः इति सूत्रस्थं कात् पूर्वग्रहणमपि अत्र ज्ञापकम् इत्युच्यते। सुट्कात् पूर्वः इति सूत्रेण सुडागमः विधीयते। सुट्कात् पूर्वः इति सूत्रेण सुडागमः कात् पूर्वः भवति इत्युच्यते। सुडागमस्तु संपरिभ्यां करोतौ भूषणे इति सूत्रेण विधीयते। तत्र प्रक्रियां वयं पश्यामः। तत्र संचस्कार इत्यत्र सुडागमः ककारात् पूर्वं भवतु इत्याशयेन सुट्कात् पूर्वः इति सूत्रं प्रणीतं। प्रथमतः चकार इति रूपं कथं भवति इति अस्माभिः ज्ञातव्यं। क्रुधातोः डुक्रीकरणे इति धातुः अस्ति, क्रुधातुः इति व्यवह्रियते। तस्य कर्तरि लिट्लकारे तिप्रत्यये तस्य परस्मैपदानाम् इत्यादिना नलादेशे सति कृ आ इति स्थिते इदानीं लिट् धातोरणभ्यासस्य इच्छनेन द्वित्वे कृ कृ आ। इदानीम् अभ्यासस्य वरत् इच्छनेन अत्वे कर्कृ आ। इदानीं कुहोश्चुः इत्यादिना अभ्यासककारस्य चकारे अनन्तरं हलादिशेष अभ्यासकार्याणि सर्वाणि प्रवर्तन्ते। तदानीं च कृ आ इति जाते। इदानीम् उत्तरखण्डस्य अचोयिणिति इच्छनेन वृद्धौ सा च वृद्धिः वरण्डपरः इच्छनेन रपरः भवति। तथा चकार आ मेलनेन चकारा इति रूपं भवति। इदानीम् अत्र सम् इत्युपसर्गपूर्वकः अयं क्रुधातुः, तदानीं संचस्कार इति रूपं भवति। इदानीम् अत्र पूर्वं धातोः उपसर्गयोगे सति तदानीम् इदानीम् अस्य रीत्या परिशीलयामश्चेत् पूर्वं धातोः साधनेन योगः, साधनेन योगात् अत्र प्रथमतः तिप्रत्ययेन योगः भवति। तदानीं द्वित्वादिकार्याणि जातानि, जाते सति इदानीं सं चकार चकार इति जातं। तदनन्तरं सम् इत्यनेन योगे इदानीं संपरिभ्यां करोतौ भूषणे इत्यनेन सुडागमः कर्तव्यः इति चेत् स च सुट्टु टित् टित्वात् आद्यन्तौ टकितौ इत्यनेन आद्यवयवत्वेन धातोः प्राप्नोति। आद्यवयवः कः अस्ति? चकार इत्यत्र चकारः अस्ति। अतः ततः पूर्वं सुडागमे सति संश्चकार इति रूपं प्राप्नोति। तथा मा भूत् इत्येतदर्थम् अत्र सुट्कात् पूर्वः इति सूत्रे कात् पूर्वग्रहणं कृतम्। इदानीम् एवं मास्तु, एवं मास्तु। इदानीं क्रुधातोः पूर्वमेव सुडागमः क्रियते। इदानीं पूर्वं किमुक्तम्? उपसर्गद्योत्यार्थान्तर्भावेणैव धातोः अर्थः कल्प्यते इत्युक्तं खलु। अतः कृ इत्यस्यैव इदानीं सम्पूर्वककृधातोः यः अर्थः स च अर्थः अत्र वर्ण्यते।
तथा चेत् आदावेव सुडागमः भवति। सुडागमे सति स्क्रु इदानीं द्वित्वे स्क्रु स्क्रु आ इदानीं अभ्यासकार्याणि इदानीम् अभ्यासे सकारः अस्ति खलु अतः अस्य षट्पूर्वाः खयः इत्यनेन अभ्यासस्य षट्पूर्वाः खयः शिष्यन्ते इत्यनेन खै ककार एव शिष्यते तदानीं तस्य कुहोश्चुः इत्यनेन चुत्वे सति चस्कार इति रूपं सिद्ध्यत्येव। अत्र द्वित्वं प्राप्नोति सुडागमः प्राप्नोति तदानीम् अनयोः द्वयोः मध्ये कः अत्र कर्तव्यः इति चेत् वस्तुतः अत्र सुडागमः अन्तरङ्गः भवति इत्युच्यते। कथं सुडागमस्य अन्तरङ्गत्वम् इति चेत् उपसर्ग अर्थसहितार्थबोधकत्वेन कृधातुनैव सर्वं बोध्यते अतः सुडागमः अन्तरङ्गः भवति। द्वित्वं तु बहिर्भूत लिट् निमित्तकत्वेन बहिरङ्गं भवति इति अन्तरङ्गत्वात् सुडागमे स्कृति चस्कार तदानीम् उपसर्गयोगे संचस्कार इति रूपं भवति। पूर्वं साधनेन युज्यते इति पक्षे तु कात्पूर्वग्रहणम् आवश्यकम् इति पूर्वं प्रतिपादितं परन्तु पूर्वं साधनेन युज्यते इति पक्षेपि कात्पूर्वग्रहणं न कर्तव्यमेव। कथम् इति चेत् पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति अनयोः पक्षयोः भेदः एवमस्ति अर्थतः शब्दतः इति। वस्तुतः अर्थतः पूर्वं धातोः उपसर्गेण योगः शब्दतस्तु साधनबोधकप्रत्ययेन पूर्वं योगः। अतः प्राचीनैः अर्थं मनसि निधाय पूर्वं धातुः उपसर्गेण युज्यते इत्युक्तं। नवीनैस्तु शब्दतः इदानीं शब्दशास्त्रं खलु एतत् अतः शब्दतः कस्य उत्पत्तिः भवति इति मनसि निधाय साधनबोधकप्रत्ययेन उपसर्गस्य पूर्वं योगः भवति इति नवीनैः उक्तम्। अतः अनयोः द्वयोः पक्षयोः तथा समन्वयः ग्रन्थकर्त्रा कृतः। इदानीं कथं निर्णयः कृतः शब्दतः शब्दशास्त्रं खलु अतः शब्दतः कस्य योगः पूर्वं भवति इति विषये महान्तं परिश्रमं कृत्वा तत्र निर्णयः कृतः। पूर्वं धातुः साधनेनैव युज्यते तदनन्तरम् उपसर्गेण इति। एवम् अर्थस्वीकारादेव प्रणिदापयति इत्यत्र नत्वं यदागमपरिभाषया साध्यते। तत्र हि एवमस्ति दाधातुः अस्ति दाधातोः निच् प्रत्ययः निच्प्रत्यये अस्ति दा इ इति भवति। तदानीम् अर्तिह्रीव्लीरीक्नुईक्ष्माय्यातां पुङ्नौ इति सूत्रेण आकारान्तधातुः अस्ति अयं दाधातुः अतः अस्य पुगागमः भवति। पुगागमः कित् कित्वात् धातोः अन्तावयवत्वेन आगच्छति। तदानीं दापु इ मेलने दापि इति भवति। अस्य कर्तरि लटि प्रथमपुरुष एकवचने तिप्रत्यये दापि ति कर्तरि शपु इत्यनेन शपि दापि आति इदानीं सार्वधातुकार्धातुक इत्यनेन गुणे अयादेशे दापयति इति रूपं भवति। इदानीं प्राणि इति अनयोः उपसर्गयोः योगे तदा निर्गदनद पत पद घुमास्यति हन्ति याति वाति द्राति प्साति वपति वहति शाम्यति चिनोति देग्धिषु च इत्यनेन उपसर्गस्थान्निमित्तात् परस्य नस्य नत्वं स्यात् गदादिषु परेषु इत्युक्तं। प्रकृते दाधातुः घुसंज्ञकः अस्ति अतः इदानीं प्रा इति उपसर्गे विद्यमानं रेफं निमित्तीकृत्य नकारस्य नत्वं कर्तव्यं। नत्वं कृतं प्रणिदापयति इति रूपं भवति इत्युक्तं। परन्तु अत्र नत्वम् इदानीं कथं भवति कारणम् अत्र दाधातोः दापयति इति यदा जातं
तदानीं पुगागमः तदानीं प्राणी इति द्वयोः उपसर्गयोः योगः कृतः। दानिरूपित उपसर्गत्वं नीत्यस्य नास्ति, अतः अत्र नेर्गत इति सूत्रेण विधीयमानं नत्वं कथं भवति इत्याशङ्कां कृत्वा यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति एकां परिभाषां स्वीकृत्य दाधातोः पुगागमः विहितः, अतः पुगागमविशिष्टस्यापि दाधातुत्वेन ग्रहणं भवति, अतः अयमपि घुसंज्ञकः भवति, अतः नेर्गत इत्यादिना नत्वं भवति इति समाहितम्। यदि पूर्वं धातोः उपसर्गयोग एव अस्ति चेत् तदानीं यदा दा इति धातुः अस्ति तदानीमेव प्राणी इति द्वयोः उपसर्गयोः योगे सति, तदानीं यदागम परिभाषाम् अन्तरापि तत्र साक्षात् दाधातु घुसंज्ञकधातुना योगात् नत्वे सिद्धे, तत्र नत्वार्थं यदागम परिभाषा पर्यन्तानुधावनं व्यर्थं स्यात्। अतः अनेन ज्ञायते पूर्वं धातुः साधनेनैव युज्यते न उपसर्गेण इति। एवमेव प्रत्येति इति रूपसिद्धिरपि अत्र पूर्वं धातुः उपसर्गे साधनेन युज्यते इति स्वीकारादेव। एतीति इण् धातोः कर्तरि लट्, कर्तरि लटि प्रथमपुरुष एकवचनम्। इण् गतौ इति धातोः कर्तरि लट् प्रथमपुरुष एकवचने तिप्रत्ययः, तिप्रत्यये एति इति ईति इति स्थिते इदानीं कर्तरि शपु इत्यनेन शपु तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक्, लुकिशति ईति, इदानीं सार्वधातुकार्थातुकयोः इत्यनेन गुणे एति इति रूपं भवति। प्रति इति उपसर्गयोगे सति प्रति एति यणादेशे प्रत्येति इति रूपं भवति। अत्र यदि धातोः पूर्वम् उपसर्गयोगः तदानीं किं भवति, प्रथमतः इण् धातोः उपसर्गेण प्रति उपसर्गेण योगे सति प्रति इ इत्यवस्थायां सवर्णदीर्घे सति प्रत्येति इति रूपं न भवति। अतः प्रत्येति इति रूपमपि धातोः पूर्वं साधनबोधकप्रत्यययोग एव इत्यत्र अस्माकं प्रमाणं भवति। एवमेव प्रत्ययः इति रूपमपि, प्रत्ययः इत्यत्र इण् गतौ इति धातोः एरच् इत्यनेन अच् प्रत्यये सति ई आ इति स्थिते इदानीं अच् प्रत्ययः आर्धातकं भवति। आर्धातकत्वात् सार्वधातुकार्थातुकयोः इत्यनेन गुणे सति ये आ अयादेशे ऐ आ अय प्रति अय यणादेशे प्रत्ययः इति रूपं भवति। अत्रापि यदि पूर्वं धातोः उपसर्गयोगः भवति चेत् तदानीं प्रति इ इत्यवस्थायां सवर्णदीर्घे सति प्रति, इदानीम् अच् प्रत्यये प्रति आ, इदानीं गुणे प्रते आ अयादेशे प्रतयः इति अनिष्टं रूपं स्यात्। अतः एतानि रूपाण्यपि अस्माकं कृते प्रमाणभूतानि भवन्ति। पूर्वं धातुः साधनेनैव युज्यते पश्चात् उपसर्गेण इत्यत्र। अत्रापि कीदृशम् उपसर्गनिमित्तकं कार्यम् अन्तरङ्गं भवति इति विषये तत्र परिभाषेन्दुशेखरकर्त्रा नागेशेन एकः परिष्कारः कृतः। यत् उपसर्गनिमित्तकं कार्यम् उपसर्गाश्रितम् उपसर्गविशिष्ट उपसर्गनिमित्तत्वात् तादृशं कार्यम् अन्तरङ्गं भवति इति। सामान्यरूपेण सर्वाणि धातु उपसर्गकार्याणि अन्तरङ्गानि न भवन्ति, एतादृशानि कार्याण्येव अन्तरङ्गकार्याणि भवन्ति इति नागेशस्य आशयः। प्रकृते संचस्कारा इत्यत्र सुट्कात् पूर्वः इति सम्परिभ्यां करोतौ भूषणे इति सूत्रेण विहित सुट् एतादृशं भवति। यद् उपसर्गनिमित्तकं कार्यम् उपसर्गसं तन्निमित्तकं कार्यं खलु सुट्, एवमेव उपसर्गाश्रितम् उपसर्गं निमित्तीकृत्य सं परि इति एतयोः उपसर्गयोः योगे इति कथनात् विशिष्टोपसर्गनिमित्तत्वात् तादृशं कार्यम् अन्तरङ्गं भवति। अतः अन्तरङ्गत्वात् अत्र सुट् भवति इति। केचन एवं वदन्ति पूर्वगतसाधननिमित्तं कार्यम् अन्तरङ्गं भवति इति केषाञ्चिन् मतं।
तत्तु न युक्तम् इति ग्रन्थकारः वदति। तत्र कारणम् एवमस्ति, प्रेद्धः इत्यत्र आद्गुणस्यापि प्रतिषेधे प्राप्ते अन्तरङ्गपरिभाषया निषेधः वारितः इति। नधातुलोपार्थातिके इति सूत्रभाष्यम् एवमस्ति। तत्र नधातुलोपार्थातिके इति सूत्रे एवं विचारः अस्ति, धात्वंशलोपः अस्ति चेत् तत्र गुणवृद्धि न भवतः इति। अत्र नधातुके इत्यस्य अयं सिद्धान्तभूतः अर्थो न, परन्तु भाष्ये आर्धातुग्रहणं किमर्थम् इत्यत्र इदानीं कश्चन विचारः कृतः। तत्र एवम् उक्तं, धात्वंशः लुप्तश्चेत् तत्र धात्वंशलोपनिमित्त आर्धधातुकम् अस्ति चेत् तत्र गुणवृद्धिः न भवतः इति। प्रकृते उपेद्धः प्रेद्धः इत्यादिस्थलेषु वयं परिशीलयामश्चेत् उपपूर्वक इ इन्धीदीप्तौ इति धातुः, इ इन्धीदीप्तौ, इदानीम् उप इति उपसर्गः पार्श्वे भवतु, इ इन्धीदीप्तौ इत्यत्र इन्ध् इति धातुः अस्ति, तस्मात् क्तप्रत्ययः कृतः। क्तप्रत्यये सति इन्ध् त, क्तप्रत्ययः कित् अस्ति, कित्वात् अनिदितां हलोपदायाः किङिति इत्यनेन नकारस्य लोपः, लोपे सति इद् त, तदनन्तरं जशस्तदोर्थोदः इत्यादि कार्याणि आगच्छन्ति, इद्धः इति रूपं भवति। उप इद्धः इत्यवस्थायाम् इदानीम् अत्र आर्धधातुकं क्तप्रत्ययनिमित्तीकृत्य नकारस्य लोपः कृतः, अतः आर्धधातुकनिमित्तलोपः अत्र अस्ति, अतः अत्र गुणवृद्धिः न भवतः इति कथनात् आद्गुणः इत्यनेन गुणः अपि अत्र न प्राप्नोति, तर्हि उपेद्धः इति रूपं न सिद्ध्यति। प्रेद्धः इत्यत्रापि एवमेव प्रेद्धः इति रूपं न सिद्ध्यति इति आशङ्कां कृत्वा तत्र बहिरङ्गो गुणः अन्तरङ्गः प्रतिषेधः असिद्धं बहिरङ्गमन्तरङ्गे इति। गुणः बहिरङ्गः भवति, अन्तरङ्गः प्रतिषेधः भवति इत्युक्तं। गुणस्य बहिरङ्गत्वं कथम् इति चेत्, गुणस्य बहिरङ्गत्वं गुणः धातोः उपसर्गस्य च क्रियते, उपसर्गस्य धात्ववयवस्य इकारस्य च क्रियते, अतः पदद्वयसम्बन्धी वर्णद्वयापेक्षम् इत्यपि वक्तुं शक्यते। अतः गुणः बहिरङ्गः भवति, अन्तरङ्गः प्रतिषेधः। प्रतिषेधस्य अन्तरङ्गत्वं कथम् इति चेत् साधनबोधकप्रत्ययनिमित्तं कार्यं कलयति, अतः तत् अन्तरङ्गं भवति। अन्तरङ्गत्वात् अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा प्रवर्तते। परिभाषा प्रवर्तते चेत् अन्तरङ्गे प्रतिषेधे कर्तव्ये बहिरङ्गस्य गुणस्य असिद्धत्वात् अत्र गुणः प्रवर्तते इत्युक्तम्। अत्र अतः अनेन पूर्वगतसाधननिमित्तम् अन्तरङ्गम् इति ज्ञायते खलु इति चेत् ग्रन्थकारः वदति, अस्माभिः किमुक्तम् इति चेत् यद् उपसर्गनिमित्तकम् उपसर्गाश्रितम् उपसर्गविशिष्टोपसर्गनिमित्तकं यत् कार्यं तादृशं धातूपसर्गकार्यम् अन्तरङ्गं भवति इत्युक्तं। प्रकृते अत्र गुणविधायकसूत्रे आद्गुणः इति सूत्रे उपसर्गस्य निमित्तकोटौ प्रवेशः नास्ति। तत्र यदि एतादृशेषु स्थलेष्वेव उपसर्गधात्वोः एव गुणः भवति इति कथयामश्चेत् तर्हि रमेशः इत्यादि स्थलेषु गुण एव न स्यात्। अतः अत्र निमित्तकोटौ उपसर्गस्य निमित्तकोटौ अप्रवेशात् अस्य अन्तरङ्गत्वं नास्ति। तावता एतद् भाष्यं स्वीकृत्य पूर्वगतसाधननिमित्तकम् अन्तरङ्गम् इति वक्तुं न शक्यते इति। किञ्च पूर्वं धातोः उपसर्गयोगे अन्योपि दोषः अस्ति। प्रभवति इत्यत्र कुगतिप्रादयः इत्यनेन समासे समासस्य इत्यनेन अन्तोदात्तः स्यात् इति। तत्र
प्रभवति इत्यत्र इदानीं भूधातुः अस्ति। भूधातोः यदि पूर्वम् उपसर्गयोगः भवति चेत् तदानीम् इदानीं भू प्र भू इत्यस्ति। इदानीं प्र इत्युपसर्गः अस्ति। भू इति अत्र कुगतिप्रादयः इत्यनेन समासः भवेत्। समासः भवति चेत् अस्तु समासे को दोषः इति चेत् समासस्य इत्यनेन समासस्य अन्त उदात्तः स्यात् इत्यनेन अन्तोदात्तस्वरः प्राप्नोति। पूर्वं धातोः साधनयोगे सति किं भवति? भवति भूधातोः तिप्रत्ययेन योगः भवति। तिप्रत्ययेन योगः अस्ति चेत् तदानीं तिङन्तत्वात् अतिङ् इति निषेधात् समासः न भवति। अतः एतदपि एकं प्रयोजनं। तर्हि इदानीं धातोः साधनबोधकप्रत्ययेन पूर्वं योगः भवति, तदनन्तरम् उपसर्गयोगः भवति इत्युक्तम्। ई कर्तरि कर्मणि लकारस्थले इदानीं साधनबोधकप्रत्ययाः ते, अतः तत्र पूर्वं धातोः साधनबोधकप्रत्ययेन योगः भवतु। नाम भावे भावलकारोपि अस्ति। भावलकारः केवलं तत्र प्रत्ययः केवलं साधुत्वार्थकः भवति, प्रत्ययस्य पृथगर्थः न भवति। तर्हि तत्र पूर्वं धातोः उपसर्गयोगः भवेद्वा इति चेत् भावविहितप्रत्ययाः अपि उपसर्गयोगात् पूर्वम् उत्पद्यन्ते। उपसर्गयोगात् पूर्वमेव भावविहितप्रत्ययानामपि उत्पत्तिः भवति इति। एतत् वस्तुतः स्वसिद्धान्तो न, वस्तुतः नागेशस्य आशयानुगुणं परिशीलयामश्चेत् भावप्रत्ययान्तानाम् उपसर्गयोग एव न भवति। तत्र उपसर्गस्य प्रादुर्भावः न भवति। कारणं तत्र भावप्रत्ययः केवलम् अनुवादार्थमेव क्रियते। साधुत्वार्थम् इति केचन वदन्ति, अनुवादार्थम् अस्माभिः क्रियते। अतः तत्र परिनिष्ठितक्रियायाः प्रतीतिरेव न भवति। अतः तत्र उपसर्गं स्वीकर्तुं अत्र विद्यमानायाः क्रियायाः न भवति। अतः उपसर्गयोगे तत्र न भवति इति। क्वचित् तथा प्रत्ययाः अपि कृताः। अत एव नेरध्ययने वृत्तम् इति सूत्रं सङ्गच्छते। तत्र नेरध्ययने इति अध्ययने अध्ययनम् इति रूपनिष्पत्तिः द्रष्टव्या। अधिपूर्वक इङध्ययने इति धातोः भावे ल्युट् प्रत्यये अध्ययनम् इति भवति। तत्र इङ् धातुः नित्यम् अधिपूर्वः। अधि ई ल्युट्, ल्युटः इवोरणाको विच्छेदेन अनादेशः। अधि ई अना। इदानीम् अधि ई इत्यत्र इकारस्य गुणे सति ए अना, अयादेशे ऐ अन अयन, अधि अयन, यणादेशे अध्ययन इति भवति। यदि पूर्वम् अत्र भावप्रत्ययस्थलेपि पूर्वम् उपसर्गेण योगे सति अधि इ इत्यवस्थायाम् आदौ उपसर्गयोगात् सवर्णदीर्घे सति अधि इति जाते, तदनन्तरं ल्युट् प्रत्ययस्य अनादेशे सति अधि अन, अधे अन, अयादेशे अधयन इति अनिष्टं रूपं स्यात्। अतः भावप्रत्ययस्थलेपि धातोः भावप्रत्ययेनैव पूर्वं योगः भवति, तदनन्तरमेव उपसर्गेण योगः भवति इति निश्चीयते। इतः परं कश्चित् विशिष्टः विचारः अस्ति। कीदृशम् अन्तरङ्गविषये अस्माभिः बहुधा उक्तम्। अर्थकृतं बहिरङ्गत्वं नास्ति, संज्ञाकृतं बहिरङ्गत्वं नास्ति इति। इदानीं कश्चित् विशिष्टः विचारः प्राचीनानाम् अस्ति। विशेषापेक्षं बहिरङ्गं भवति, सामान्यापेक्षम् अन्तरङ्गं भवति इति। विशेषापेक्षं बहिरङ्गं कुतः भवति इति चेत् ते एवं वदन्ति, विशेषधर्मेषु सामान्यधर्माणामपि तत्र समुच्चयः भवति। अतः तत्र सामान्यधर्माः अपि भवन्ति,
विशेषधर्मापि भवन्ति। अतः विशेषापेक्षं यदस्ति तत् बहिरङ्गं भवति। सामान्यापेक्षं यदस्ति तत् तत्र केवलं सामान्यधर्माणामेव अपेक्षा अस्ति, विशेषधर्माणाम् अपेक्षा नास्ति। अतः सामान्यापेक्षम् अन्तरङ्गं भवति इति कैयटदीक्षितादयः वदन्ति। तेषाम् अयमाशयः। इदानीम् एकं रूपं ते प्रदर्शयन्ति रुद्यात् इति। रुदधातुः अस्ति, आदादिकः अस्ति। अस्य कर्तरि लिङि विधिलिङि प्रथमपुरुष एकवचने तिप्रत्यये ऋद् ति इति स्थिते इतश्च इचरेण इकारलोपः ऋद् त् इति जाते अत्र कर्तरि शप् भवति, शपः अधिप्रभृतिभ्यः शपः इचनेन लुग् भवति। अत्र यासुट् परस्मैपदेषु उदात्तोङिच्च इचनेन यासुडागमः। यासुट् टित्वात् आद्यवयवत्वेन आगच्छति प्रत्ययस्य। अनन्तरं तिप्रत्ययस्य सुडागमोपि आगच्छति। उभयोः सकारयोः लिङ्गस्थलोपो अनन्त्यस्य इचनेन लोपः भवति। लोपे सति ऋदु यासु सुतु आसीत्, इदानीं द्वयोः सकारयोः लोपे ऋद् यात् रुद्यात् इति रूपं भवति। अत्र ऋद् त् इत्यवस्थायां शप् कृतं, शपः लुक् कृतम्। इदानीं यासुट् परस्मैपदेषु उदात्तोङिच्च इचनेन यासुडागमः प्राप्नोति। रुदादिभ्यः सार्वधातुके इति सूत्रेण सार्वधातुकस्य रुदादिभ्यः परस्य सार्वधातुकस्य इडागमः स्यात् इत्यनेन इडागमः प्राप्नोति। इदानीं किं भवति इति चेत् यासुट् अत्र अन्तरङ्गः, रुदादिभ्यः सार्वधातुके इति इडागमः बहिरङ्गः इत्युक्तं। तत्र यासुटः अन्तरङ्गत्वं कथम् इति चेत् यासुट् केवलं यासुट् परस्मैपदेषु उदात्तोङिच्च इति सूत्रम्। अतः परस्मैपदं निमित्तीकृत्य एव यासुट् भवति। अतः लिङ्गं निमित्तीकृत्य च। अतः एतद् सामान्यापेक्षमस्ति। सामान्यापेक्षत्वात् एतद् अन्तरङ्गं भवति। रुदादिभ्यः सार्वधातुके इति विधीयमानः इडागमः बहिरङ्गः भवति। कारणं तत्र रुदादिभ्यः इत्युक्तं। रुदादयः के इति ज्ञानार्थं धातुज्ञानम् आवश्यकं। तदानीं ततः परं रुदादिगणपठितधातुज्ञानम् आवश्यकं। सार्वधातुके परे इत्युक्तं, सार्वधातुके इत्युक्तं। सार्वधातुकं नाम किं? तिंशित् सार्वधातुकं, सार्वधातुज्ञानं, तिङ्ज्ञानम्, एवं सर्वेषां बहूनां ज्ञानम् अत्र अपेक्षितमस्ति। अतः यासुट् बहिरङ्गः भवति इत्युक्तं। तत्रैव अतः विशेषापेक्षं बहिरङ्गं, सामान्यापेक्षम् अन्तरङ्गम् इति वक्तव्यम् इति तेषाम् आशयः। तत्र कैयटवचनमपि अनुदात्तङ्गितात्मनेपदम् इति सूत्रस्थ कैयटवचनमपि अत्र प्रमाणं भवति। कैयटः एवं उक्तवान्, लमात्रापेक्षया तिबादयः अन्तरङ्गाः, लकारविशेषापेक्षाः स्यादयः बहिरङ्गाः इति। कदाचित् लुट्टुस्थाने स्यादयः वक्तव्यो वा तिबादयः वक्तव्यो वा इति। लुट्टुस्थाने इति न, लुटः तिबादयः वक्तव्यो वा अथवा स्यादयः वक्तव्यो वा इति। शताशील्लुटोः इति कथनात् स्यादयो वा इति चेत् तिबादयः लकारस्य स्थाने विहिताः, स्यादयः शताशील्लुटोः इति लृट् लुट्टु इति कथनात् विशेषापेक्षाः भवन्ति। अतः बहिरङ्गाः भवन्ति इति कैयटम् अपि अत्र प्रमाणं भवति इति प्रमाणत्वेन प्रदर्शयन्ति। तत्तु न युक्तमिति ग्रन्थकारः वदति। कारणं विशेषापेक्षं सामान्यापेक्षम् इति वस्तुतः तत्र विभागः कर्तुं शक्यते चेदपि तत् अन्तरङ्गबहिरङ्ग विषये प्रयोजकं न भवति इति ग्रन्थकारस्य आशयः। कारणं ग्रन्थकारेण पूर्वमेव उक्तं, सप्तम्याद्यन्ततया उपात्तं शब्दस्वरूपमेव निमित्तत्वेन गृह्यते इति अङ्गपदेन निमित्तमेव गृह्यते। तदपि सप्तम्याद्यन्ततया उपात्तं भवतु, तादृशं शब्दस्वरूपमेव अत्र अङ्गशब्देन गृह्यते इति कथनात् एतादृशम् अन्तरङ्गत्वं वा बहिरङ्गत्वं वा तत्र शास्त्रे न स्वीकर्तव्यम् इति। तत्र
तर्हि इदानीं कैयटोक्तवचनविषये स्यादीनां बहिरङ्गत्वं कथम् इति चेत् स्यादीनां परनिमित्तकत्वेन बहिरङ्गत्वं यतो लृड् निमित्तकत्वेन न तु विशेषापेक्षत्वेन बहिरङ्गत्वम् अत एव एतादृशः अन्तरङ्गविचारः भाष्ये न क्वापि कृतः भाष्ये एतादृशविचार एव नास्ति अतः विशेषापेक्षं बहिरङ्गं सामान्यापेक्षम् अन्तरङ्गम् इति विचारः भाष्यविरुद्धः इति ग्रन्थकारः अभिप्रैति तर्हि मतुप्सूत्र सूत्रं परिशीलयामश्चेत् तत्र कश्चित् विचारः अस्ति तद्विचारं परिशीलयामश्चेत् विशेषापेक्षं बहिरङ्गं सामान्यापेक्षम् अन्तरङ्गम् इति तत्र अस्ति इति भाति तद्भाष्यं किञ्चित् परिशीलयामः तदस्त्यास्त्यस्मिन् इति मतुपु इति मतुविधायकं सूत्रं तत्र सूत्रे एवं विचारः कृतः पञ्चगावः यस्य सन्ति सः पञ्चगुः इत्यत्र अस्त्यर्थः अस्ति अतः अस्त्यर्थसत्वात् मतुप् कुतो न भवति इत्याशङ्क्य अयं कः समासः इति आदौ विचारः कृतः बहुव्रीहिः वा अथवा द्विगुसमासो वा इति सन्दिह्य द्विगुः इति निश्चयः कृतः निश्चित्य मत्वर्थे द्विगोः प्रतिषेधो वक्तव्यः इति प्रतिषेधवचनं वक्तव्यम् इति सिद्धान्तिना तत्र उक्तं तस्मिन् प्रसङ्गे बहुव्रीहि द्विगुसमासयोः मध्ये अन्तरङ्गबहिरङ्गविचारः भाष्ये कृतः तत्र विशेषापेक्षं बहिरङ्गं सामान्यापेक्षम् अन्तरङ्गम् इति व्यवहारः स्पष्टं बोध्यते तन्नास्ति इति भवान् कथं वदति इति चेत् तेन भाष्येण भवान् वदति चेत् इदानीं भाष्येण साकं विरोधः भवेत् खलु इति चेत् उच्यते पञ्चन् जस् गो जस् इति अलौकिकविग्रहवाक्यम् अत्र मतुपः प्राप्तिमाशङ्क्य असामर्थ्यात् प्रत्येकन्न भवति विशिष्टात् अप्रातिपदिकत्वात् न भवति समासेन उक्तत्वात् समासात् न भवति इति सिद्धान्तिना उक्तं तत्र समासेन मतुवर्थस्य उक्तत्वेपि मतुप्रत्ययः भवत्येव भो यथा पाञ्चनापितिः इत्यत्र द्विगोः तद्धितः कृतः तत्र एवं पञ्चानां नापितानाम् अपत्यम् इति विग्रहे तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तद्धितार्थे द्विगुसमासे पञ्चनापितशब्दात् अत ई इत्यनेन ई प्रत्यये आदिवृद्धौ यस्येति लोपे पाञ्चनापितिः इति रूपं भवति अत्र तद्धितार्थस्य समासेन उक्तत्वेपि पुनः तद्धितः कृतः तद्वत् अत्रापि मतुवर्थस्य उक्तत्वेपि मतुप् कुतो न इति चेत् उच्यते पाञ्चनापितिः इत्यत्र तद्धितार्थस्य उक्तत्वेपि तद्धितप्रत्ययस्य पुनः उत्पत्तौ द्विगोर्लुगनपत्ये इति सूत्रं प्रमाणं तथा हि पञ्चसु कपालेषु संस्कृतः पुरोडाशः पञ्चकपालः अत्र पञ्चन् सुप् कपाल सुप् इति अलौकिकविग्रहवाक्ये तद्धितार्थोत्तरपदसमाहारे च इति तद्धितार्थे द्विगुसमासः ततः संस्कृतं भक्षाः इत्यनेन अण्प्रत्ययः तस्य द्विगोर्लुगनपत्ये द्विगोः निमित्तं यः तद्धितः अजादिः अनपत्यार्थः प्राग्दीव्यतीयः तस्य लुक् स्यात् इत्यर्थकेन अत्र अणः लुकि पञ्चकपालः इति रूपं भवति अत्र तद्धितार्थस्य उक्तत्वेन समासात् तद्धितः तद्धित एव न भवति इति चेत् तस्य लुग्विधानं कथं संगच्छते तद्धित एव न भवति तर्हि तस्य लुग्विधानं कथं संगच्छते इत्याशङ्क्य अत्र तद्धितार्थस्य उक्तत्वेपि तद्धितः उत्पद्यते द्विगुरयं पञ्चकुशब्दः पञ्चकुशब्दादपि एवं तद्धितः प्राप्नोति इति कैयटः अयं पञ्चकुशब्दः न द्विगुसमासः
द्विगुः द्वैमातुरः पाञ्चनापितिः इत्यादौ सावकाशः। अतः परेण बहुव्रीहिणा द्विगुः बाध्यते। अतः अयं बहुव्रीहिः इति सिद्धान्तिना समाहितं। ततः परं भाष्ये एवं विचारः वर्तते, अपवादत्वाद् द्विगुः प्राप्नोति इति। तत्र कैयटः अन्यपदार्थे सुबन्तमात्रस्य विधीयमान बहुव्रीहेः संख्यायाः तद्धितार्थे विधीयमानो द्विगुः विशेषविहितत्वाद् बाधकः प्राप्नोति इति। अतः अयं द्विगुः इति पूर्वपक्षः। ततः परम् अन्तरङ्गत्वात् बहुव्रीहिः इत्युक्तं। का अन्तरङ्गता? अन्यपदार्थे बहुव्रीहिः विशिष्टे अन्यपदार्थे द्विगुः तस्मिंश्चास्य तद्धिते अस्ति ग्रहणं क्रियते इति भाष्यग्रन्थः। तत्र कैयटः एवं व्याख्यानं कृतवान्, अधिक अस्त्यर्थापेक्षमत्वर्थनिमित्तो द्विगुः बहिरङ्गः इति। अन्यपदार्थमात्रबोधकत्वेन बहुव्रीहिः अन्तरङ्गः। अन्यपदार्थापेक्षया अधिक अस्त्यर्थापेक्षत्वेन द्विगुः बहिरङ्गः इति कैयटस्य आशयः। अनेन व्याख्यानेन विशेषापेक्षं बहिरङ्गं सामान्यापेक्षम् अन्तरङ्गम् इति विचारः भाष्यसम्मतः इति भाति खलु इति चेत् उच्यते, अयम् अन्तरङ्गबहिरङ्गविचारः न सिद्धान्तिनः, अपवादत्वादित्येव सिद्धान्तिनः वचनं। यदि कैयटोक्तरीत्या सामान्यापेक्षस्य अन्तरङ्गत्वे सवर्णदीर्घस्य यण्बाधकत्वं न स्यात्। यण्विधिः अच्सामान्यापेक्षकः, सवर्णदीर्घः सवर्ण अजपेक्षकः। अतः यण् अन्तरङ्गः भवेत्, सवर्णदीर्घः बहिरङ्गः स्यात्। अतः यण सवर्णदीर्घस्य बाधः न स्यात्। शास्त्रे सवर्णदीर्घेण यण् बाध्यते। वस्तुतः अन्यत्र स्वस्वस्थलेषु चरितार्थयोः द्वयोः शास्त्रयोः एकस्मिन् लक्ष्ये प्राप्तौ विप्रतिषेधे परङ्कार्यम् इत्यनेन परशास्त्रस्यैव प्राबल्यम् उचितम् इत्याशयेनैव भाष्ये अत्र अपवादत्वाद् बहुव्रीहिः इत्युक्तम्। अत्र भाष्यसरणिं परिशीलयामश्चेत् अधिकापेक्षत्वेनैव द्विगोः बहिरङ्गत्वं न तु विशेषापेक्षत्वेन। अतः विशेषापेक्षं बहिरङ्गम् इति इत्यंशः भाष्य असम्मतः। अत एव भाष्ये सुबन्तसामान्यापेक्षः बहुव्रीहिः तद्विशेषापेक्षः द्विगुः इति नोक्तम्। अन्यपदार्थे बहुव्रीहिः विशिष्टे अन्यपदार्थे द्विगुः इति भाष्यवचनात् अर्थकृतबहिरङ्गत्वं भाष्यसम्मतम् इति न वक्तव्यम्। यतोहि भाष्ये अर्थकृतबहिरङ्गत्वं तु न स्वीक्रियते इति ग्रन्थकारेण उक्तं खलु। कारणम् अस्य वचनस्य एकदेशयुक्तित्वेन नात्र भाष्यकारस्य नैर्भर्यम्। अत एव मतुप् सूत्रे अस्तिग्रहणस्य प्रयोजनान्तरमुक्तं, तच्च अस्तीति विभक्तिप्रतिरूपक अव्ययस्य मतुप् सिद्धिः तेन अस्तिमान् इति रूपं भवति इत्युक्तम्। एवञ्च विशेषापेक्षस्य बहिरङ्गत्वं भाष्यसम्मतं नास्ति इति प्रदर्शितं। विशेषापेक्षस्य बहिरङ्गत्वं न इत्यत्र सूत्रकारसम्मतिरपि अस्ति। विशेषापेक्षस्य बहिरङ्गत्वं सामान्यापेक्षस्य अन्तरङ्गत्वञ्च न सूत्रकृत् सम्मतम्। अत एव तदोस्सस्सावनन्त्ययोः इति सूत्रे अनन्त्ययोः इति चरितार्थम्। तथा हि सः इत्यत्र तच्छब्दात् प्रथमैकवचने सुप्रत्यये तद् सु इति स्थिते त्यदादीनामः इत्यनेन अत्वं प्राप्नोति। अनेन सूत्रेण सत्वञ्च प्राप्नोति। प्रथमतः सत्वे अन्त्यस्यापि दकारस्य सत्वे प्राप्ते तस्य माभूत् अनन्त्यस्यैव भवतु इत्येतदर्थम् अनन्त्यग्रहणं कृतं। तेन सद् सु इति स्थिते त्यदाद्यत्वे सः इति रूपं भवति। यदि विशेषापेक्षं बहिरङ्गम् इति विचारः सूत्रकृत् सम्मतः स्यात् तदा विभक्तिसामान्यापेक्षत्वेन आत्वम् अन्तरङ्गं भवति, सत्वं बहिरङ्गं भवति। अतः अन्तरङ्गत्वात् अत्वे ता सु इति जाते इदानीम् अन्त्यस्य प्राप्तेरेव अभावेन तद्वारणार्थं क्रियमाणम् अनन्त्यग्रहणं व्यर्थीभूय विशेषापेक्षस्य बहिरङ्गत्वं नास्ति इति ज्ञापयति। ज्ञापिते तु निरुक्तरीत्या
अनन्त्यग्रहणस्य आवश्यकता वर्तते। अयञ्च विचारः पादः पत् इति सूत्रे भाष्यकैयटग्रन्थेष्वपि दृश्यते। अतः विशेषापेक्षं बहिरङ्गं सामान्यापेक्षम् अन्तरङ्गम् इति व्यवहारः शास्त्रसम्मतो न।